भद्रं तन्नासु वा ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ समिद्युवते वृषन्नग्ने विश्वान्यर्यः इडस्पदे सविद्यते तनो वसून्याभर सङ्गच्छध्वं संवदध्वं सम्भोमरांसि जानताम् देवा भागं यथा पूर्वे सञ्जानाना उपासते समानो मन्द्रस्समिति समानी समानं मनस्तः चित्तमेषाम् समानं मन्त्रमभिमन्त्र एव समानेन वो हविषा जुहोमि समानी वहापोदित्समाना हृदयानि वः समानमस्तु वो मनो यथा वस्तु सहासरे अथ घनपाठः ॐ सङ्गच्छध्वं गच्छध्वं तं सङ्गच्छध्वं तं सङ्गच्छध्वं तं सङ्गच्छध्वं तं गच्छध्वं तं सङ्गच्छध्वं गच्छध्वं तं वदध्वं वदध्वं सङ्गच्छध्वं गच्छध्वं तं वदध्वं संवदध्वं वदध्वं तं संवदध्वं तं संवदध्वं तं संवदध्वं तं वदध्वं तं संवदध्वं